नमो नमः। आङ्ग्लनववर्षस्य हार्दिकम् अभिनन्दनं। बालभारतीपत्रिकायाः आङ्ग्लनववर्षस्य प्रथमे अङ्के सुस्वागतम्। प्रतिवर्षे जनवरी मासे 14 दिनाङ्के मकरसङ्क्रमणं भवति। मकरसङ्क्रान्तिः भारतीयानां प्रमुखपर्वसु अन्यतमम्। अस्मात् दिनात् एव परमपूज्यस्य उत्तरायणस्य आरम्भः भवति। केषुचित् राज्येषु जनाः वाताटानाम् उड्डयनम् अपि कुर्वन्ति। नगरेषु वाताट आपणाः विभिन्न आकारैः वर्णरञ्जितवाताटैः सुसज्जिताः सन्ति। किन्तु स्वहस्तनिर्मितं वाताटस्य आनन्दम् अपूर्वः खलु? अस्य अङ्कस्य विषयः अस्ति वाताटस्य स्वनिर्माणम्। आगच्छतु। वाताटस्य निर्माणार्थम् आवश्यकसामग्री अस्ति दीर्घाकारं वर्णपत्रम्, अपरं किञ्चित् लघुवर्णपत्रं, 2 कृशयष्टिका, कर्तरी, लेपनपट्टिका, लेपः, सूत्रतन्तुः। प्रथमं दीर्घाकारं वर्णपत्रं वर्गाकारे परिवर्तनीयः। वर्णपत्रं पुटीकृत्वा अतिरिक्तं कर्गजं कर्तयतु। कर्तरी सावधानीपूर्वकः उपयुज्यतु। इदानीं वर्णपत्रं वर्गाकारः अस्ति। मध्यभागे विकर्णस्थाने एका कृशयष्टिका लेपेन स्थापयतु। कृशयष्टिका वर्णपत्रं दृढीकरोति। लेपनपट्टिका अपि योजयतु। तस्योपरि अपरा कृशयष्टिका स्थापनीयः। चित्रानुसारेण लेपः अथवा लेपनपट्टिका उपयुज्य कृशयष्टिका स्थापयतु। लेपनपट्टिका कर्तनम् अपि सावधानीपूर्वकं करोतु। इदानीं सूत्रतन्तुः योजयामः। अङ्कणी अथवा लेखनी उपयोगयतु। वर्णपत्रे
किञ्चित् अधस्तात् तथा मध्यभागे कृशयष्टिकासमीपे छिद्राणि कुर्मः। छिद्रैः उपयुज्य सूत्रतन्तुं योजयतु। अन्ते एकं लघुपुच्छं लेपेन प्रसज्जयतु। पश्यन्तु, अधुना अस्माकं शोभनं वाताटः सिद्धः अस्ति। मकरसङ्क्रमणदिने अस्य आनन्दम् अनुभवन्तु। धन्यवादः। पुनर्मिलामः।